నా పేరు మా చెప్పండి. నా పేరు చంద్రిక. మా అమ్మ పేరు అశ్విని. మా డాడీ పేరు జగదీష్ రామ్. శ్లోక టీచర్ పేరు పూర్ణిమ టీచర్. ఓం శ్రీ కృష్ణాయ పరమాత్మనే నమః. ఉండండి ఒక్క నిమిషం. ఒక్క నిమిషం. వ్యామిశ్రేణేవ వాక్యేన వ్యామిశ్రేణేవ వాక్యేన బుద్ధిమోహయసీవ మే తదేకం వద నిశ్చిత్య ఏన శ్రేయోః వాప్నుయామ్. శ్రీ భగవానువాచ లోకేऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भात् ऐश्वर्यं पुरुषोऽश्नुते गतसन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि चादुतिष्ठत्य कर्मकृत् कार्यते व्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान्विमूढात्मा विद्याचारः स उच्यते कर्म यस्त्विन्द्रियाणि मनसा ब्रह्मोद्भवं विद्धि कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अगायुनिन्द्रियारामः मूकं पार्थ स जीवति यस्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कारणं न विद्यते नैव तस्य कृते नादः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कर्षितव्यपाशयः तस्मादसक्तः सततं कायं कर्म समाचर असक्तो न्याचरं कर्म सर्वाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते यद्यदाचरति श्रेष्ठः न मे पादास्ति कर्तव्यम् लोकेषु किञ्चन नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि यदि ह्यमन्नवर्तेय जातु कर्मण्यतन्द्रितः ममवत्नानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोकाः भूयां कर्म चेदः शङ्करस्य च कर्ता स्याम् उपहन्यामि मा प्रजाः श्रेयान् स्वधर्मो विगुणः श्रेयान् स्वधर्मो विगुणः श्रेयान् स्वधर्मो विगुणः परधर्मा स्वनुष्ठितात् तदमे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छनपि वाष्णेय बलादिव नियोजितः कर्मण श्रीभगवानुवाच काम एष क्रोध एषः रजोगुणसमुद्भवः महाशनो महापात्मा इत्येनं वैरिणं धूमेनाव्रियते वह्निः यथा दर्शो मलेन च ततोल्बेनावृतो गर्भः यथा तेनेनमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय निष्ठुरेणानलेन च इन्द्रियाणि मनो बुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनम् तस्मात् मनीन्द्रियाण्यादौ नियम्य परदर्शभ पाप्मानं रजहिष्येनं ज्ञानविज्ञाननाशनम् एवं परम्परा प्राप्तम् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकालेनेह महता योगो नश्यः परन्तप स एवायं मया तेता योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतत् विजानीयां तमादौ प्रोक्तवानिति श्रीभगवानुवाच
बहूनि मे व्यतीतानि जन्मानि तव चार्जुना तान्यहं वेद सर्वाणि तत्त्वं वेत्त परन्तप स एव अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वाधिष्ठाय तमवानात्ममायया वीतरागभयक्रोधाः Teacher, say again, teacher. वीतरागभयक्रोधाः पीतरागवय क्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मत्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम भक्तानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके विद्ये भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमहं विद्यकर्तारमह्यहम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो विजानाति कर्मभिर्न स पद्यते निराशीर्यतचित्तात्मा निराशीर्यत चित्तात्मा यत्र सर्वपरिग्रहः शारीरं केवलं कर्म पूर्वमाप्नोति किल्बिषम् एतच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः तमःसिद्धावस्थौ च कृत्वापि न निपत्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मात्मनं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव देव गन्तव्यं ब्रह्मकर्म समाधिनाम् दैवमेवापरे यज्ञं योगिनः पर्युपासते यज्ञायाचरतः कर्म समग्रं మళ్ళీ చెప్పు దైవమేవాపరే యజ్ఞం दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मणावापरे यज्ञं यज्ञेनैवोपजुह्वति शादादीनीन्द्रियानन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संचितव्रताः अपाने जुह्वन्ति प्राणं प्राणे पानं तथा परे प्राणापानौ गतिरुत्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्यते यज्ञविदः यज्ञक्षपितकल्मषाः अग्न्यश्चाश्रद्दधानश्च आज्ञश्च श्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्य यज्ञस्य नायं लोकोऽस्ति न परः सुखं संशयात्मनः योगसंन्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तमकर्माणि निबध्यन्ति धनञ्जय सन्न्यासस्तु महाबाहो सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म अचिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् स्वशन् प्रलपन् विसृजन् गृह्णन् मुनिहं निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रमिवाम्बसा कायेन मनसा बुद्ध्या केवलैर्निन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा न शुद्धयेत् बाह्यस्पर्शेष्वसक्तात्मा बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते यहि संस्पर्शजा भोगाः दुःखयोनय एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः शक्नोति हैव यस्तोडुं प्राक्शरीरविमोक्षणात् कामक्रोधवियुक्तानां कामक्रोध మళ్ళీ చెప్పు నాన్న శక్నోతి హైవయస్సోఢుం మళ్ళీ చెప్పు
शक्यो धियाय वयस्सोढुम् प्राक्शरीरविमोक्षणात् क्रोधोद्भवं विद्धि कामक्रोधोद्भवं वेगम् कामक्रोधोद्भवं वेगं सयुक्तस्य सुखी नरः सुखोऽन्तरा रामः तथा ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणम् तुषेक्षीमकल्मषाः छिन्नद्वैतायतात्मानः प्रियं सन्तरिष्यसि మళ్ళీ చెప్పు చిన్నద్వైతాయతాత్మానః छिन्नद्वैतायतात्मानः सर्वभूतं हितेरताः कामक्रोधवियुक्तानां यतीनां अभितो ब्रह्मनिर्वाणं वर्तते विजितात्मना उद्धरेदात्मनात्मानं चिक्षुषैवान्तरे ब्रो प्राणापानो समाकृत्वा नासाभ्यन्तरचारिणो उद्धरेदात्मनात्मानं उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मानस्तस्य येनात्मैव आत्मनः अनात्मनश्च शत्रुत्वे वर्तेतात्मैव शत्रुवत् चितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुखदुःखेषु तदा मानापमानयोः समं कायशिरोग्रीवम् शिरोग्रीवं धारयन् चलं स्थिरः सम्प्रेक्ष्य नासिकाग्रंसं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रतेः मनः संयम्यमच्चित्तः युक्त आसीत् मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानः सुखेन ब्रह्म संस्पर्शम् కాదు నాన్న మళ్ళీ చెప్పు యుంజన్నేవం సదాత్మానం युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमापदं स्थामधिगच्छति नतस्तु योगोऽस्ति न चैकान्तमनुष्णतः न च विस्वप्नशीलस्य जाग्रतो नैव चार्जुन शनैः शनैरुपरमेत् शनैरुपरमेत् उद्यातुर्हृदयः आत्मसंस्थं मनः कृत्वा किञ्चिदपि चिन्तयेत् यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशत्नयेत् प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी नियतमानसः योगी कल्मषः सुखेन संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः आत्मौपम्येन सर्वत्र सर्वं च मयि पश्यति तस्याहं కాదు నాన్న మళ్ళీ చెప్పు ఆత్మౌపమ్యేన సర్వత్ర आत्मौपम्येन सर्वत्र समं पश्यति अर्जुन सुखपयोदिव दुःखं स योगी परमो मतः अर्जुन उवाच योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वास्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमादिबलवदृढं तस्याहं निग्रहं मन्ये वायुर्यदुष्करम् असंयतात्मना योगः दुष्प्राप इति मे मतिः वश्यात्मना तु यतता शक्यो वातुमुपायतः अर्जुन उवाच अथ केन మళ్ళీ చెప్పిది వశ్యాత్మనా తు యతత शक्यो वातुमुपायतः अर्जुन उवाच अयति श्रद्धयोपेतः योगाचलितमानसः अप्राप्य योगसंसिद्धिं काङ्गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः छिन्नाभ्रनिवश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः प्रति
संशयं कृष्ण चेतुमर्हस्य शेषतः त्वरन्यसंशयस्यास्य चेतानाशुपपद्यते पूर्वाभ्यासेन तेनैव पूर्वाभ्यासेन तेनैव यते व्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मादि वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकिल्बिषैः पूज्यते चेत् अनेकजन्म संसिद्धः ततो याति पराङ्गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मेभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन योगिनामपि सर्वेषां तद्गतेनान्तरात्मना हि शत्रुं मा श्रद्धावान् भजते यो मां समे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम तृतीयोऽध्यायः ఒక్కసారి చాప్టర్ 3 లో 4th శ్లోక రిపీట్ చేయనన్నా. న కర్మణామనారంభాత్ మనారంభాత్ నైష్కర్యం పురుషోష్ణుతే నైష్కర్యం కాదు, నైష్కర్మ్యం పురుషోష్ణుతే. ఇందాక కూడా అలాగే చెప్పావు నువ్వు, అందుకే రిపీట్ చేయమన్నాను. సో అదొకటి కరెక్ట్ చేసుకో. తర్వాత చాప్టర్ 4 లో 26th శ్లోక చెప్పమ్మా. ఒక్క నిమిషం. శ్రోత్రాదీనింద్రియాణన్యే శ్రోత్రాదీనింద్రియాణ్యన్యే. ఆ శ్రోత్ర దగ్గర ఒక రావొత్తు ఎక్కడో ఎక్కొడుతున్నావు, మళ్ళీ చెప్పు. శ్రోత్రాదీనింద్రియాణన్యే న్యన్యే న్య శ్రోత్రాదీనింద్రియాణ్యన్యే. ఓకే, నెక్స్ట్ దానిలో శబ్దాదీన్ విషయానన్యే, అక్కడ నన్యే వస్తుంది, పైన న్యన్యే. ఓకే, ఆ యావత్తు ఇంపార్టెంట్. నా ఆ రెండు కొంచెం కేర్ఫుల్ గా చదువుకో. 26th శ్లోక. ఓకే, అలాగే 40th ఒకసారి చెప్పు. అజ్ఞశ్చ శ్రద్ధధానశ్చ అజ్ఞశ్చాశ్రద్ధదానశ్చ సంశయాత్మా వినశ్యతి నాయం లోకోస్తి యజ్ఞస్య నాయం లోకోస్తి న పరః నాయం లోకోస్తి న పరః సుఖం సంశయాత్మనః. పైన సంశయాత్మ అంటున్నావు, కింద సంశయాత్మ అంటున్నావు. సో రెండు ఒకలా చెప్పు, సంశయాత్మ అని చెప్పు. ఓకేనా, రెండు ఒకేలాగా చెప్పాలి. అజ్ఞశ్చ శ్రద్ధధానశ్చ సంశయాత్మ వినశ్యతి నాయం లోకోస్తి న పరః న సుఖం సంశయాత్మనః. ఓకే, రెండు ఒకేలా చెప్పు. తర్వాత 6th చాప్టర్ లో 25th శ్లోక ఒకసారి చెప్పమ్మా. శనై శనైరు పరమేత్ శనైరు పరమేత్ బుద్ధ్యాగృహీతయా ఆత్మ. కరెక్ట్. ఇందాక గృహీతయా యహ అన్నావు అనుకుంటా, ఏదో మిస్టేక్ అయింది ఇందాక అక్కడ. ఓకే, 45th ఒకసారి చెప్పు. ప్రయత్నాద్యతమానస్తు యోగి సంశుద్ధ కిల్బిషః. ఓకే, కిల్బిషై అన్నావు ఇందాక, ఇప్పుడు కరెక్ట్ చేసుకున్నావు. ఓకే మా, వెల్ డన్, చాలా బాగా చెప్పావు. చిన్న చిన్న మిస్టేక్స్ వచ్చాయి, పర్వాలేదు, అవి కరెక్షన్ చేసుకో. ఎక్సలెంట్. ఓకే, వెరీ గుడ్. ఇన్ఫాక్ట్ చాలా బాగా చెప్పావు, హ్యాపీ. ఓకే, ప్రాక్టీస్ చేస్తూ ఉండు, వదలొద్దు. సరేనా? ఓకే నాన్న, see you again in 4th module. Okay? Okay, Yeah, teacher. bye.